ओंकारार्णव भासमानव पुषमोंकारवाच्यं विभुम् ओतप्रोत जगच्छराचरतनु ओजस्विदूरङ्गमम् ओड्याणाभिधपीठिकान्तरलसद्देवि सनाथं शिवम् ओजोनायकमण्डलस्थमुडुराच्चूडं नटेशं भजे शिवया विराण्मयमहि हित्पङ्कजस्थं सदा ह्रीणानां शिवकीर्तने हितकरं हेलाहृदां मानिनम् ह्रीबैरादिसुगन्धवस्तुरुचिरुं हेमाद्रिबाणासनम् हित्यं नटेशं भजे श्रीमद्ज्ञानसभान्तरे प्रविलसत् श्रीपञ्चवर्णाकृतिं श्रीवाणी विनुताङ्घ्रिपङ्कजयुगं श्रीवल्लभेनार्चितं श्रीविद्यामनुमोदितं श्रितजनश्रीदायकं श्रीधरं श्रीचक्रान्तरवासिनं शिवमहं श्रीमन्नटेशं भजे भोजमुखं नमज्जलनिधि नारायणेनार्चितम् नाकौको नगरी नदी विलसितं नागाजिनालङ्कृतम् नानारूपकनर्तनादिचतुरन्नालीकजान्वेषितं नादात्मानमहं नगेन्द्रतनयानाथं नटेशं भजे मध्यस्थं मधुवैरिमार्गितपदं मध्वंशनाथं प्रभुं मारारातिमतीव मञ्जुवपुषं मन्दारगौरप्रभं मायातीतमशेषमङ्गलनिधिं मद्भावनाभावितं मध्ये व्योमसभल्लसन्तमखिलं मान्यं नटेशं भजे पूजितपादुकं शिवकरं शीतांशुरेखाधरं शिल्पं भक्तजनावने शिथिलिताघोघं शिवाया प्रियं शिक्षाकारणमम्बुजासन शिरोभूषं सुशीलं प्रभुं शीतापाङ्गविलोकनं शिवकरं श्रीमन्नटेशं भजे वाणीवल्लभवन्द्यवैभवयुतं वन्दारुचिन्तामणिं वाताशाधिपभूषणं वरकृपावारान्निधिं योगिनं वाञ्छापूर्तिकरं वलारिविनुतं वाहीकृतं नायकं वामाङ्गाब्दवराङ्गनं वरकृपावासं नटेशं भजे लक्षाधीशसखं यमप्रमथनं यामिन्यधीशाननं यं यद्धंसकरं यतीन्द्रविनुतं यद्घक्रियाधीश्वरं याज्यं याजकरूपिणं यमधनैर्यत्नोपल्भ्याङ्घ्रिकं यानीभूतर्षं यदुद्भवनुतं देवीं नटेशं भजे श्रीमायाविलसच्चिदम्बरमहापञ्चाक्षरैरङ्कितान् श्लोकान् येनुदिनं पठन्ति नितरां चिन्तामणिनामकान् तेषां भाग्यविशेषमायुरधिकं विद्यावरान् सत्सुतान् सर्वाभीष्टमसौ ददाति सहसा श्रीचित्सभाधीश्वरः।